नमस्ते प्रिय प्रेक्षकाः। ज्योतिषशास्त्रे योगविषयः एव वयमत्र चर्चां कुर्मः। पूर्वेद्युः सूर्यचन्द्रयोः योगः एव मया चर्चां कृतः अस्ति। अद्य एतस्मिन् विषये सूर्यकुजयोः योगः एव अत्र वयं पठामः। भौमेन अघरदं श्लोकेऽस्मिन् सूर्यकुजयोः योगः इत्थं होराचार्यः वराहमिहिर आचार्यः विशदीकरोति। भौमेन अघरदम्। अत्र भौमेन सहितः रविः अघरदः भवति इत्यर्थः। दुष्कर्माणि प्रति सः व्यावृतः भवति। अत्र द्वयोः क्रूरग्रहयोः संयोगात् क्रौर्यवासनां वर्धयति। अतः तादृशयोगयुक्तः नरः अत्यन्तं क्रौर्ययुक्तः सन् दुष्कर्मणि व्यावृतः भविष्यति इति श्लोकस्य अस्य सारांशः। धन्यवादः।